समवर्तत पथ्यान् भूमिर्तिशश्रोत्राहार तदा लोकानम् अकल्पयन् वेदाहमेतं मुरनं महान्तम् आदित्यवर्णं तमसत्प्रकारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते दादाभरस्तुत्यावदाचहार चक्रप्रविद्वान् वेदस्वदस्रः त्वमेवं चित्वा उदायमोदे नान्यत्वं विद्यते यनाय तदा पवित्रवति गर्भे हन्तः यागं गोत्रो हजायत इन्द्रमाननसो जातः चक्षुर्सूर्यो हजायत मुखादिन्द्रश्च अग्निश्च प्राणाद्वायुरजायत मुखं किमस्य कौबाहो आभूरोपादा उच्चेत् ब्राह्मणोः स्यमकमादेशाः देवायज्ञमतन्मता वसन्तोऽस्यासीधार्जम् भीष्मायुष्मश्रेवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वं तेजानः यदन्येनागिरोहति एतावानस्य महिमाम् अतोऽक्षाया गच्छपूरुषः आलोह्येहाभापुनः तदा विश्वं विक्रामद विश्वातत्त्वमविष्णयन् भवावादस्वसङ्गतेः क्षीरस्नानं समर्पयामि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ आप्यायः समेतदे विश्वतस्वानरश्मियन् भवावाजस्वसङ्गतेः क्षीरस्नानं समर्पयामि ॐ आप्यायः समेतदे विश्वातस्वानरश्मियन् भवावाजस्वसङ्गतेः